श्री गणेशाय नमः। हरिः ॐ सहस्रशीरेखा पुरुखः सहस्राक्षः सहस्रपात सभूमिगुं सर्वतस्प्रत्वात्यतिष्ठदशाङ्गुलम् पुरुख एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्य सानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायाश्च पुरुखः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं देवी त्रिपादोर्ध्व उदयत्पुरुखः पादोस्येह भवत् पुनः ततो विश्वं व्यक्रामत्सा सनानसने अभि ततो विराडजायत विराजो अधिपुरुखः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञाः सर्वहूतरिचः सामानि जग्गिरे छन्दागुंसि जग्निरे तस्माज्जदुस्तस्माद्दजायत तस्माद्दशवा अजायन्त येके चोभयादतः गावो जग्गिरे तस्माज्जाता अजावयः तां यज्ञं बहिर्खिप्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋखयश्च ये जतपुरुखं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्यः कृतः ऊरो तदस्य जदवैस्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आशीदन्तरिक्षगुं शिष्णोर्द्योः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रा तथा लोकान् अकल्पयन् जतपुरुखेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्म इदमः सारद्धविः सप्ताशासन् परिधयस्त्रीः सप्तशमिधः कृताः देवा यद्यज्ञन्तन्वान अबध्नन् पुरुखं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्य शन्ना ते हनाकं महिमानः सचन्त्रजतरपूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमे तं पुरुखं
महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वा ति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मन् जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वैवं ब्राह्मणो विद्या तस्य देवा अशन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमशविनौ व्यातम् इष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण